अत्याशा अयुक्ता। कालरुद्रस्य उत्तमा कृशभूमिः आसीत्। दैवानुग्रहेण तत्प्रदेशे काले काले वृष्टिः भवति स्म। अतः कुटुम्बपोषणार्थं यावत् आवश्यकं ततोपि अधिकम् एव आयं प्राप्नोति स्म कालरुद्रः। तथापि तस्य जीवने तृप्तिः न आसीत्। मया महाधनिकत्वं प्राप्तव्यम् इति प्रबला इच्छा आसीत् तस्य। कदाचित् तं ग्रामं प्रति कश्चन सिद्धपुरुषः आगतवान्। तस्य समीपं गत्वा कालरुद्रः पृष्टवान्, मानवेषु धनिक-दरिद्रभेदः किमर्थं भवति इति। पूर्वजन्मनः कर्मणः फलस्य अनुगुणं भवति सर्वम् अपि। क्वचित् मानवस्य शक्तिसामर्थ्यादिकम् अपि अत्र कारणं भवति इति उक्तवान् सिद्धपुरुषः। महाधनिकत्वं प्राप्तव्यम् इति मम महती इच्छा इति उक्तवान् कालरुद्रः। तदर्थं भवान् वाणिज्यं करोतु इति सूचितवान् सिद्धपुरुषः। तत् मया न शक्यते इति सूचितवान् कालरुद्रः। तर्हि कस्याञ्चित् कलायां निपुणः भवतु भवान् इति उक्तवान् सिद्धपुरुषः। तदपि न शक्यते मया इति उक्तवान् कालरुद्रः। महाजनान् शरणं गच्छतु इति सूचितवान् सिद्धपुरुषः। तदपि न शक्यते एव इति उक्तवान् कालरुद्रः। आशनवसनादिकं क्लेशं विना प्रचलति। दिनानि सुखेन गच्छन्ति सन्ति भवतः। एवं स्थिते अपि धनिकत्वं प्राप्तव्यम् इति इच्छा अयुक्ता एव इति तं बोधितवान् सिद्धपुरुषः। धनिकत्वं प्राप्तव्यम् इति इच्छा मानवसहजा। सा अयुक्ता तु सर्वथा न। अदृष्टबलं स्यात् चेत् धनिकत्वं सिद्ध्येत् इति खेदमिश्रितस्वरेण उक्तवान् कालरुद्रः। सामर्थ्याभावे सति प्राप्तव्यम् अदृष्टकृतं सौभाग्यं चिरकालं न स्थास्यति। तथापि तादृशं सौभाग्यं प्राप्तव्यम् एव इति यदि भवतः प्रबला इच्छा अस्ति तर्हि अहम् एकं मन्त्रम् उपदिशामि। तस्य जपः कृतः चेत् भवतः पुरतः निधिदेवः प्रत्यक्षः भविष्यति। यावत् भवान् इच्छति तावत् धनं दातुम् अर्हति सः इति उक्तवान् सिद्धपुरुषः। एतत् श्रुत्वा नितरां सन्तुष्टः कालरुद्रः, एवं तर्हि तं मन्त्रं शीघ्रम् उपदिशतु कृपया इति प्रार्थितवान्। मन्त्रोपदेशात् पूर्वं भवता निधिदेवस्य विषये किञ्चित् श्रोतव्यम् अस्ति। धनवतां सकाशे स्थितं धनम् अपनीय याचनाकर्ते ददाति सः। यः अन्याय्येन धनं सम्पादितवान् भवति तदीयम् एव धनम् अदृश्यीकृत्य अन्यस्मै ददाति सः। निधिदेवेन दत्तं धनं मासं यावत् अन्यस्य दृष्टिगोचरं न भवति। अतः एव स्वीकर्ता मासात् पूर्वं तस्य उपयोगं कर्तुं न अर्हति। एकस्य पुरतः निधिदेवः सकृत् एव दृष्टिगोचरः भवति, न तु बहुवारम्। अत्याशावान् ततः प्रयोजनं प्राप्तुं न अर्हति प्रायः इति उक्तवान् सिद्धपुरुषः। सर्वस्य श्रवणानन्तरम् अपि कालरुद्रः पुनरपि प्रार्थितवान् यत् तं मन्त्रम् उपदिशतु कृपया इति। सिद्धपुरुषः मन्त्रोपदेशं कृत्वा, श्वः प्रातः स्नात्वा एतं मन्त्रं भवान् जपतु, तदा निधिदेवः भवतः पुरतः प्रत्यक्षः भविष्यति इति उक्तवान्। कालरुद्रः गृहं गतवान्। रात्रौ अल्पापि निद्रा तेन न प्राप्ता। अनन्तरदिने प्रातः महता उत्साहेन स्नात्वा सिद्धपुरुषेण बोधितं मन्त्रम् उच्चारितवान् सः। अनन्तरक्षणे एव
कृष्णकायः पुरुषः तस्य पुरतः प्रत्यक्षः जातः। सः गम्भीरस्वरेण कालरुद्रम् उक्तवान्, अहम् अस्मि निधिदेवः। भवान् यावत् धनम् इच्छति तावत् प्रार्थयतु तावत् इति। एतत् श्रुतवतः कालरुद्रस्य सन्तोषस्य पारम् एव न आसीत्। सः भक्त्या निधिदेवं नमस्कृत्य प्रार्थितवान्, मह्यं कोटिमितानि सुवर्णनाणकानि आवश्यकानि इति। भवतु नाम, तावत् दास्यामि। तावत् धनम् अत्र भूमौ एव पातयामि उत तदर्थं भवता पेटिकादिकं सज्जीकृतम् इति पृष्टवान् निधिदेवः। देवाधिदेव, मम गृहस्य प्राचीनप्रकोष्ठे एका महापेटिका अस्ति। सा च रिक्ता एव अस्ति। तस्यां भवान् धनं पातयतु इति निवेदितवान् कालरुद्रः। अस्तु तर्हि, सूर्योदयानन्तरं तां पेटिकाम् उद्घाटयतु तावत् इति सूचयित्वा निधिदेवः अदृश्यतां गतः। सर्वं स्वप्ने प्रवृत्तम् इव भासते स्म। सूर्यकिरणानाम् उदयपर्यन्तं कालरुद्रः अस्वस्थचित्तः सन् गृहे इतस्ततः अटितवान्। सूर्योदयानन्तरं सः पेटिकाम् उद्घाटितवान्। तत्र धनराशिः एव आसीत्। एतावता धनेन अहं वैभवोपेतं जीवनं यापयितुं शक्नोमि इति चिन्तयन् सः महान्तं सन्तोषम् अनुभूतवान्। अकस्मात् कालरुद्रः एतावन्तं सन्तोषं कथं प्राप्तवान् इति न ज्ञातवतः तस्य मातापितरौ, पत्नी, पुत्रः वा। यद्धनं केवलेन मया दृश्यते तस्य विषये इदानीम् एव मया कुत्रापि न वक्तव्यम्। मासानन्तरं सर्वान् वदिष्यामि इति चिन्तयन् कालरुद्रः सन्तोषस्य कारणं कमपि न उक्तवान्। प्रतिदिनं सः प्रकोष्ठं प्रविश्य पेटिकास्थं धनं दृष्ट्वा दृष्ट्वा सन्तोषम् अनुभवति स्म। एवम् एव सप्ताहद्वयम् अतीतम्। अथ एकदा पेटिकास्थं धनम् अदृश्यं जातम्। एतस्मात् कालरुद्रस्य हृदयं स्तब्धम् इव। एतद्धनं मत्तः ऋते अन्येन केनापि नैव दृष्टम्। तथापि एतत् कथम् अदृश्यतां गतम्? सः सिद्धपुरुषः एव किमपि कृतवान् स्यात्। अतः एतद्विषये सः एव प्रष्टव्यः इति चिन्तयित्वा कालरुद्रः सिद्धपुरुषस्य समीपं गन्तुम् उद्युक्तः। अत्रान्तरे तेन ज्ञातं यत् सप्ताहात् पूर्वम् एव सः सिद्धपुरुषः एतं ग्रामं परित्यज्य मधुरापुरं गतवान् अस्ति इति। अतः कालरुद्रः मधुरापुरं प्रति एव प्रस्थितवान्। यावत् सः मधुरापुरसमीपम् आगतवान् तावता रङ्गराजः तस्य अभिमुखम् आगत्य, आये, निध्यञ्जनौषधीमूलं खनता निधिः यथा प्राप्तः तथा भवन्तं द्रष्टुं प्रस्थितस्य मम पुरतः भवान् एव उपस्थितः खलु। सौभाग्यकरम् एतत्। भवन्तं द्रष्टुम् एव अहं प्रस्थितवान् आसम् इति उक्तवान्। मत्सकाशे किं कार्यं भवतः इति पृष्टवान् कालरुद्रः। सर्वं विस्मृतं वा भवता? मम पुत्री भवतः पुत्राय दातव्या इति प्रस्तावः यदा कृतः तदा भवान् वरदक्षिणारूपेण 500,000 सुवर्णनाणकानि अपेक्षितवान् आसीत्। तदा मत्समीपे तावत् धनं न आसीत्। किन्तु इदानीं 1,00,000 सुवर्णनाणकानि दातुम् अपि सामर्थ्यम् आगतम् अस्ति मम। एतं विषयं भवन्तम् उक्त्वा विवाहसम्बन्धं दृढीकृत्य गच्छाम इति विचिन्त्य अहं भवद्गृहं प्रति प्रस्थितः आसम्। अन्ये वराः मया न प्राप्येरन् इति मा चिन्तयतु भवान्।
पूर्वं प्रस्तावः कृतः आसीत् इत्यतः अहं भवत्समीपम् आगन्तुम् उद्युक्तः आसम् इति उक्तवान् रङ्गराजः। एतावद्धनं कथं प्राप्तं भवता? इति आश्चर्येण पृष्टवान् कालरुद्रः। सर्वं सिद्धपुरुषस्य दयया सम्पन्नम् इति उक्तवान् रङ्गराजः। आवां विवाहप्रस्तावविषये अनन्तरं वार्तालापं करवाव तावत्। मया त्वरया सह सिद्धपुरुषः द्रष्टव्यः इति उक्तवान् कालरुद्रः। ततः रङ्गराजः कालरुद्रं सिद्धपुरुषस्य समीपं नीतवान्। तावता सिद्धपुरुषः तम् अपि ग्रामं परित्यज्य अन्यं ग्रामं गन्तुं सन्नाहं कुर्वन् आसीत्। कालरुद्रस्य मुखात् प्रवृत्तं सर्वं श्रुत्वा सः उक्तवान्, अत्याशा न लाभाय इति मया उक्तम् आसीत्, तथापि भवता तत् न अवधारितम्। अतः निधिदेवात् प्रयोजनं प्राप्तुं न शक्तम् इति। वस्तुतः किं वा प्रवृत्तमत्र इति कुतूहलेन भक्त्या च पृष्टवान् कालरुद्रः। कोटिपरिमितानि सुवर्णनाणकानि यदा प्राप्तानि तदा भवान् महापुरुषः संवृत्तः। वस्तुतः तु तद्धनं भवता न्याय्येन मार्गेण स्वपरिश्रमेण सम्पादितः न आसीत् खलु। अतः यदा अन्यः कोटिमितं धनं प्रार्थितवान् तदा भवत्समीपस्थं धनं निधिदेवेन अदृशीकृत्य अन्यस्मै दत्तम्। यदि भवान् 10,000 20,000 वा याचितवान् स्यात् तर्हि तद्धनं निधिदेवस्य स्मृतिपथे न अस्थास्यत्। अथवा अन्यः कोटिसुवर्णनाणकानि यदि प्रार्थितवान् न स्यात् तर्हि अपि तावद्धनं भवत्समीपे अवशिष्टम् अभविष्यत्। किन्तु एतस्मिन् काले अत्याशावन्तः सन्ति अनेके। अतः बहवः कोटिमितम् एव धनं याचन्ते तं निधिदेवम्। तत्कारणतः कोटिमितं तद्धनं पुनः पुनः स्थानपरिवर्तनं कुर्वत् भवति इति मन्दहासपूर्वकम् उक्तवान् सिद्धपुरुषः। एतत् श्रुत्वा म्लानतां प्राप्नुवन् रङ्गराजः, हा हन्त, मया अपि कोटिमितानि सुवर्णनाणकानि एव प्रार्थितवान् आसन्। न ज्ञायते तस्य धनस्य का गतिः जाता इति वदन् वेगेन स्वगृहं गतवान्। एतावता तत् अन्यत्र गतं स्यात्, अन्यथा सप्ताहाभ्यन्तरे वा गच्छेत् इति उक्त्वा सिद्धपुरुषः अन्यं ग्रामं गतवान्। रङ्गराजस्य का गतिः स्यात् इति द्रष्टुं कालरुद्रः यावत् रङ्गराजस्य गृहं गतवान् तावता रङ्गराजः उद्घाटितायाः पेटिकायाः पुरतः उपविश्य हस्तद्वयेन शिरः गृहीत्वा दिग्भ्रान्त्या आकाशं पश्यन् आसीत्। यत् प्रवृत्तं तत् अवगच्छन् कालरुद्रः, मित्र, अलं चिन्तया, आवयोः जीवने सौभाग्यं सकृत् दृष्टिगोचरं सत् अदृश्यताम् अगच्छत्। अत्याशा अयुक्ता इति सिद्धपुरुषः बोधितवान् आसीत् चेदपि आवाम् अत्याशां कृतवन्तौ यत् तस्य फलम् एतत् इति वदन् रङ्गराजस्य सान्त्वनं कृतवान्। भवता यावत् इष्यते तावतीं वरदक्षिणां दत्त्वा भवतः पुत्राय मम पुत्रीं दातव्या इति सङ्कल्पितम् आसीत् मया, किन्तु सर्वं धूलिसात् जातम् इति वदन् अश्रूणि पातितवान् रङ्गराजः। मित्र, अत्याशाकारणतः हानिं प्राप्तवन्तौ आवां समानदुःखिनौ। मम पुत्रः जामातृत्वेन प्राप्तव्यः इति खलु आसीत् भवतः इच्छा, ताम् अहं पूरयिष्यामि। वरदक्षिणां किञ्चिदपि अस्वीकृत्य एव भवतः पुत्रीं स्नुषात्वेन स्वीकरिष्यामि। अतः अलं खेदेन इति उक्तवान् कालरुद्रः।
एतत् श्रुत्वा रङ्गराजः तावन्तं सन्तोषं प्राप्तवान् यावान् सन्तोषः निधिप्राप्तिः भवेत्। कथा समाप्ता।